ॐ नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। नारद उवाच। एवं दैत्यसुतैः पृष्टो महाभागिवतो सुरः। उवाच स्मयमानस्तान् स्मिरन्मदनो भासितम्। प्रह्लादुवाच। पितरि प्रस्थिते स्माकं तपसि मन्दिराचलं। युद्धोद्यमं परं चक्रुर्विबुधा दानवान् प्रति। पिपीलिकैरहिरिव दिष्ट्या लोकोपितापनः। पापेन पापो भक्षीति वादिनो वासवादयः। तेषामतीव लोद्योगं निशम्यासुरयूथपाः। बध्यमानाः सुरैर्भीता दुद्रुवुः सर्वतो दिशम्। कलत्रपुत्रमित्राप्तान् ग्रहान् पशुपरिच्छदान्। नावेक्षमाणास्त्वरिताः सर्वे प्राणपरीप्सवः। व्यलुम्पन् राजशिबिर ममरा जयकाङ्क्षिणः। इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत्। नीयमानं भयोद्विग्नान् रुदतीव पुररीमिव। यदृच्छया गतस्तत्र देवर्षे ददृशे पथि। ब्राह्मणीनां सुरपते नेतुमर्हस्य नागसम्। मुञ्च मुञ्च महाभाग सतीं परपरिग्रहम्। इन्द्रोवाच। आस्ते स्यात् जठरे वीर्यामविषयं सुरद्विषः। आस्यतां यावत् प्रसवं मोक्षेऽथ पदवीं गतः। नारदुवाच। अयं निष्किलविषः साक्षान् महाभाग्यवतो महान्। त्वया न प्राप्स्यते संस्थामनन्तानुचरो बली। इत्युक्तस्तां विहायेन्द्रो देवर्षिर्मानयन् वचः। अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययौ। ततो नो मातर्मृषिः समानीय निजाश्रमम्। आश्वास्ये होस्यतां वत्से यावत्ते भर्तुरागमः। कथयित्यवाचि देवर्षे रन्ति साप्य कुतो भया। यावद्दैत्यपतिर्घोरात् तपसो न न्यवर्तत। ऋषिं पर्यचरत् तत्र भक्त्या परमया सती। अन्तर्वत्नी स्वगर्भस्य क्षेमायेच्छा प्रसूतये। ऋषिः कारुणिकस्तस्याः प्रादादुभयमीश्वरः। धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलम्। तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान् मातुस्तिरोधते। ऋषिणानु गृहीतं मां नाधुनाप्यजहाति स्मृतिः। भवतामपि भूयान्मे यदि श्रद्दधते वचः। वैसारथी धीः श्रद्धातः स्त्रीबालानां च मे यथा। जन्माद्याः षडिमे भावा द्रष्टा देहस्येनात्मनः। फलानामिव वृक्षस्य कालेनेश्वरमूर्तिना। आत्मा नित्योऽव्ययः शुद्ध एकः क्षेत्रज्ञ आश्रयः। अविक्रियः स्वदृग्हेतुर्व्यापको संयनाव्रतः। एतैः द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः। अहं ममेत्ये सद्भावं देहादौ मोहजं त्यजेत्। स्वर्णं यथा ग्रावसु हेमिकारः क्षेत्रेषु योगैस्तदभिज्ञाप्नुयात्। क्षेत्रेषु देहेषु तथात्मयोगै रथ्यात्मविद् गतिं लभेत। अष्टौ प्रकृतयः प्रोक्तास्त्रय एव हि तद्गुणाः। विकाराः षोडशाचार्यैः पुमानेकः समन्वयात्। देहस्तु सर्वसङ्घातो जगत्कस्थोरिति द्विधा। अत्रैव मृग्यः पुरुषो नेति नेतीत्यतत्यजन्। अन्वये व्यतिरेकेण विवेकेन सतात्मना। सर्गस्थानसमाम्नायै विमृशद्भिर्सत्वरैः। बुद्धिर्जागरणं स्वप्नः सुषुप्ति प्रीतिवृत्तयः।
तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः। एभिस्त्रिवर्णैः पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुद्धिः गन्धैर्वायुमिवान्वयात्। एतद्वारो हि संसारो गुणकर्म निबन्धनः अज्ञानमूलोपार्थोऽपि पुंसः स्वप्नो विवेश्यते। तस्मात् भवद्भिः कर्तव्यं कर्मिणां त्रिगुणात्मनां द्विजनिर्हरणं योगः प्रवाहो परमो धियः। तत्रोपाये सहस्राणामयं भगवतोदितः यदीश्वरे भगवति यथा यैरञ्जसारथिः। गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च सङ्गेन साधुभक्तानामीश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहध्यानात् तल्लिङ्गेच्छाधरादिभिः। हरिः सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधु मानयेत्। एवं निर्जित षड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवति यया सल्लभते रतिम्। निशम्य कर्माणि गुणानतुल्यान् वीर्याणि लीलातनुभिः कृतानि यदाति हर्षोत्पुलकाश्रुगद्गदं प्रोत्कण्ठे उद्गायति रौति नृत्यति। यदा ग्रहग्रस्त इव क्वचिद्धसत् या क्रन्दते ध्यायति वन्दते जनं मोहो स्वसन्भक्ति हरे जगत्पते नारायणेत्यात्ममतिर्गतत्रपः। तदा पुमान् मुक्ति समस्तबन्धनस् तद्भावभावानुकृता सया कृतिः निर्दग्धबीजानुसयो महीयसा भक्तिप्रयोगेण समेत्यदोक्षजम्। अदोक्षजालम्बमिहासुभात्मनः शरीरिणः संसति चक्रशातनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास् ततो भजध्वं हृदे हृदीश्वरम्। कोटिप्रयासो सुरबालका हरे रूपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः रायः कलत्रं पशवः सुतादयो ग्रहामहि कुञ्जरकोशभूतयः सर्वेऽर्थकामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत्प्रियं चलाः। एवं हि लोकाः पृथिवीः कृतामि चैष्णवः सातिशयान निर्मलाः तस्माददृष्टश्रुतदूषणं परं भक्त्यैके संभजतात्मलब्धये। यदत्यर्थे कर्माणि विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यासम् अमोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः सदाप्नोति हया दुःख मनीहायाः सुखाव्रतः। कामान् कामयते कामे यदर्थमिह पुरुषः स वै देहस्तु पारत्यो भङ्गुरो यात्युपैति च किमुप्यावहितापत्य दारागारिधनादयः राज्यं कोशि गजामात्य प्रत्याक्ता ममितास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्कासैः नित्यानन्दे महोदधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निःसेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मानुवर्तिना कर्मभिस्तनुते देह मुह्यं त्वाविवेकतः। तस्मादर्थाश्च कामाश्च धर्माश्च यद्युपाश्रयाः भजतानि हयात्मान मनीहं हरिमीश्वरम्। सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः स्वकृतैः कृतानां जीवसंज्ञितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन् मुकुन्द चरणं स्वस्ति मां स्यात् यथा वयम्। नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः प्रीडनाय मुकुन्दस्य न व्रतं न बहुज्ञता न दानं न तपोने च न शौचं न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद् विडम्बिनं ततो हरौ भगवति
भक्तिं कुरुत दानवाः आत्मौपम्येन सर्वत्र सर्वभूतात्मनीश्वरे। दैत्याः यक्षरक्षांसि स्त्रियः शूद्राः व्रजौकसः खगा मृगाः पापजीवाः सन्ति ह्यच्युततां गताः। एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परः स्मृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।